हङ्कार समदुःखसुखक्ष्मी महायोगपीठे तटी भीमरत्या वरं कुण्डरिकाय दातुं मुनिन्द्रे समागत्य तेष्टमानन्दकन्दम् परब्रह्म हलिङ्गं भजे पाण्डुरङ्गम् अलङ्का पुरी रम्यसिंहासनस्तम् पदं भोजतेजस्फुरतिप्रदेशं विदिन्द्रादिदेव सदा स्तूयमाणं भजे ज्ञानदेवम्

श्रीचरण श्रीगुरू चेती नमस्कार प्रभु तुम्हें महेशाची मूर्ति आनी दुबारसे भक्ति जरी गोलगंगावती तरी स्वीकार मस्तक पाया पायावरी या वारकी सतान सेवक दादो तुम चाला अहो स्वामी तुपया या यावरी वरी न करा जजे गि किलावास